पार्थाय प्रतिबोधितां भगवता नारायणेन नस्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनी अम्ब त्वा मनुसन्दधामि भगवद् गीते भवत्वे षिणी नमोऽस्तु ते व्यासविशा येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय तोत्र मेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतगुहे गीता। नमः वसुते सुतं देवं स चाणूरमर्तनं देवही परमानन्दं कृष्णो वन्दे जगद्गुरु ओपरमात्मे श्री नम श्रीमद्भगवीता अथ प्रथमोध्या उवाच धर्म धर्मक्षेत्रे कुरुक्षेत्रे समवेता but नायका मम सैन्यस्य स्वज्ञातीबिते भवान् भीष्मश्च कर्णश्च कृपश्च समिति नयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च अन्ये अर्जुन उवाचनयोर्भयोर्मध्येऽर्थं स्थापय मे श्रुत यावदेतान्नीषे होर्धुकामानवस्थितान् कैर्मया सभयोद्धव्यमस्मिन् समुद्य अर्जुन उवाच ऋष्मम् स्वजनं कृष्णुस्मं समुपस्थितम् सीदन्ति मम गात्राणि कञ्च परिशुष्यति देवश्च शरीरे मे रो जायते आदीवं स्रंसते हस्ता चैव मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमागवे न काङ्क्षे विजयम् कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द नवा वा येषामर्थे काङ्क्षितो स्तथैव च पितामहा मातुलाश्वशुरा पौत्रा शालासम्बन्धिनस्तथा एतान्न हन्तुमिच्छामिघ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य एतो हिन्दुमहीकृते निहद्यधार्तराष्ट्रान्न ैतानाथतायिनः तस्मान् मार्हा वयम् हन्तुन्धातराष्ट्रान् स्वबान्धवान् स्वजनम् हि कथम् मत्वा सुखिलस्याम माधव यद्यप्येतेन पश्यन्ति लोभो भवत चेतसः लक्षय कृतम् मित्रद्रोहे च पातकम् तन्न ज्ञेयमस्माभि आपादस्मान्निवर्तितुम् कुलक्षय कृतम् दोषम् कुलक्षये प्रणश्यन्ति कुलधर्मा